हरे नमः गुरुवायूरप्पा चरणं नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा दशकं 19 பிரச்சேதர்கள் சரிதம். वृद्धोस्तु नप्ता मृदुधर्मकर्मडः प्राचीनबर्हिर्युवदौषधधृधौ प्रच्छेदशो नाम सुच्छेदसुधा अजीजनत्वत्करुणाङ्कुरानिव पितुःशिश्रूक्षा निरदस्य शासनात् भवत्तपस्या निरदा दशाभिते वयोनिधिं पश्चिममेत्य दत्तडे सरोवरं सन्तदृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवे सेवकदर्शनादृतः प्राकाशमासाद्य पुरःप्रच्छेदसाम् उपादिशद्भक्तदमस्तवस्त्वं जपन्तस्तम्यमी जलान्तरे भवन्तमासे विशदायुतं समाहा भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववर्णशीघ्रता तभोभिरेषा मदिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि भावितः पितापि तेषां गृहयादनारद प्रदर्शिदात्मा भवतामदां ययो प्रदर्शिदात्मा भवदात्मदां ययो कृपाफलेनैव पुरःप्रसेदसां प्राकाशमाकाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभेर्भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रच्छेदसां धावदयाचदामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुदिश्च कामथा अवाप्य कान्तां धनयामहीरुहां तया रमध्वं दशलक्षवत्सरी सुदोस्तु दक्षो ननु दक्षिणाच्च मां प्रयास्यदेति न्यकतो मुदैवदान् ददश्च दे भूतलरोधिनस्तरून् कृतादगन्धोतृगिणेन वारिताः तदश्च दे भूतलरोधिनस्तरून् कृतादगन्धोतृगिणेन वारिताः द्रुमैश्च दत्तां धनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृदाध्वराः प्रच्छेदसो नारदलब्धया धिया अवापुरानन्तपदं तदाभितस् त्वमीशवातालयनाथ पाहि माम्. श्री हरये नमः गुरुवायूरप्पा चरणं नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा.